इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः जतिन शर्मा। आदौ मुख्यवार्ताः। जनधन योजना देशस्य आर्थिक सशक्तीकरणे क्रान्तिकारी भूमिकां निर्वहतीति प्रधानमन्त्रिणः मोदिनः वक्तव्यम्। नेपाल तिब्बतयोः भीषणाप्लावेन मृतकानां संख्या 38,500 यावत् अभवत्। सार्धैकसहस्रतोऽप्यधिकाः जनाः विलीनाः। नेपाले 90-200 भारतीयाः असम्पर्किताः। मन्त्रालयेन आपदुद्धरणकार्याणि च तीव्रीकृतानि। चीने 5.1 परिमाणमितं भूकम्पानन्तरं नेपाले नूतन जलप्लावनसङ्कटस्य सूचना। वित्तमन्त्री निर्मला सीतारामन् अद्य 6 दिवसीय प्रवासाय यूएस प्रस्थिता। अपि च PSA बुडापेस्ट ओपन प्रतियोगितायाः अन्तिमस्पर्धायाम् अद्य रात्रौ भारतस्य वेलावन् सेन्थिलकुमारः हंगरी देशस्य बालाज फार्कस वर्येण सह स्पर्धिष्यते। अथ वार्ताः विशदीकृत्य। प्रधानमन्त्री जनधन योजनायाः 12 वर्षाणि पूर्णतां गतानि। देशे वित्तीय समावेशनस्य परिदृश्य परिवर्तनदिशि अयं हि कश्चन महत्वपूर्णः पदक्रमः वर्तते। 14,2000 वर्षे अस्मिन्नेव दिने प्रधानमन्त्रिणा नरेन्द्रमोदिना एषा योजना समारब्धा। प्रधानमन्त्रिणा उक्तं यत् विगतेषु 12 वर्षेषु जनधनयोजनायाः अभूतपूर्वपरिवर्तनकारिणां परिणामानां प्रभावः अद्भुतः अस्ति। सामाजिकान्तर्जालपटले श्रीमोदी अलिखत् यत् जनधनयोजना वित्तीयसमावेशनं संवर्धयितुं देशस्य जनान् शक्तीकर्तुं च महत्वपूर्णां भूमिकां निर्वहति। प्रधानमन्त्री जनधनयोजनायाः अन्तर्गतम् अधुनावधि 59 कोटितोऽपि अधिकाः लेखाः उद्घाटिताः। अत्र लेखासु आहत्य 17,000,300 कोटि रूप्यकाणि स्थापितानि सन्ति। इयं योजना विश्वस्य बृहत्तमा वित्तीय समावेश परिकल्पना रूपेण विद्यते। एषा योजना सर्वेभ्यः भारतीयेभ्यः बैंक प्रवेशं सुकरं करोति। भ्रातृभगिन्योः अगाध स्नेहसम्बन्धस्य प्रतीकभूतं रक्षाबन्धन पर्व अद्य समग्र देशे महोल्लासेन आचर्यते। अस्मिन् पावनावसरे राष्ट्रपतिना, उपराष्ट्रपतिना अथ च प्रधानमन्त्रिणा अद्य नवदिल्ल्यां विभिन्नानां विद्यालयानां संस्थानां च छात्रैः बालकैश्च सह इदं पर्व सोत्साहं समनुष्ठितम्। प्रधानमन्त्री नरेन्द्रमोदी श्वः उज्बेकिस्तानस्य 2 दिवसीय प्रवासाय ताश्कन्द नगरं गमिष्यति। यात्रावधौ प्रधानमन्त्री उज्बेकिस्तानस्य राष्ट्रपतिना शौकत मिर्जियोयेव वर्येण सह उच्चस्तरीयवार्तां करिष्यति। अस्याः वार्तायाः मुख्यम् उद्देश्यं भारत उज्बेकिस्तानयोः रणनीतिकसम्बन्धान् नूतनाम् उच्चतां नेतुम् अस्ति। नेपाल तिब्बत सीमायां विनाशकारिणा जलौघेन मृतानां संख्या समेध्य 38,500 जाता। सीमायाः उभयतः सम्प्राप्तम् अपि 45,500 जनाः विलुप्ताः सन्ति। साहाय्योद्धारदलानि नदीतीरेषु पृथुषु वसतिषु च जीवितान् जनान् अन्विषन्ति। ते जलौघेन प्रवहितशरीराणि अन्विष्य आनयन्ति। परन्तु भोटेकोशी नद्याः उद्गमस्थलं निकषा नवनिर्मितं जलबन्धयुतं सरोवरमालक्ष्य सम्प्रति चिन्ता प्रवर्तते। अधिकारिणः शङ्काकुलाः सन्ति यत् जलबन्धस्य विफलतया पुनरेकदा कश्चन भीषणः शक्तिशाली जलप्रवाहः आगन्तुमर्हति। अनेन आपद्वर्धनं साहाय्योद्धारकार्यं च प्रभावितं भविष्यति। अधुनावधि नेपालस्य सुरक्षाकर्मिणः प्रभावितजनपदेभ्यः 800 जनान् सुरक्षितस्थानेषु प्रापितवन्तः। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते।
सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीयतन्त्रांशे अपि समुपलब्धो भविष्यति। विदेशमन्त्री डॉक्टर सुब्रह्मण्यम जयशंकरः अद्य नेपाले अनुवर्तमानानि साहाय्योद्धारकार्याणि उद्दिश्य चर्चाम् अकरोत्। एकस्मिन् सामाजिकान्तर्जालपटले डॉक्टर जयशंकरः अवदत् यत् काठमाण्डु बीजिंगयोः वर्तमानाभ्यां भारतीयदूतावासाभ्यां भारतीयनागरिकाणां स्थितिविषये सद्यस्तनसूचनाः उपलम्भिताः। तेन एतदपि उक्तं यत् विदेशमन्त्रालयेन सम्बद्धैः विभागैः नेपालाय प्रेषणीयानां साहाय्यसामग्रीणां विषये संसूचितास्ति। केन्द्रीयवित्तमन्त्री निर्मला सीतारामन् इत्येषा अद्यारभ्य संयुक्तराज्यस्य 6 दिवसीय सर्वकारीययात्रायां भविष्यति। स्वकीय अमेरिका यात्रावधौ सा शिकागो, एश्विले, न्यूयॉर्क नगराणां प्रवासं करिष्यति। शिकागोनगरे वित्तमन्त्री प्रमुखनिवेशकैः सह एकायां गोल्मेज संगोष्ठ्यां भागं ग्रहीष्यति। अथ च अशासकीयक्षेत्रस्य प्रमुखैः, मुख्यकार्यकारी अधिकारिभिः, अध्यक्षैः, वरिष्ठप्रतिनिधिभिः च सह सम्भाषणं विधास्यति। अस्यां यात्रायां सा शिकागो नगरस्थैः भारतीयसमुदायस्य जनैः सह अपि संवादं करिष्यति। एश्विल नगरे श्रीमती सीतारामन् अमेरिका देशस्य अध्यक्षतायाम् आयोज्यमाने G20 वित्तमन्त्रिणां तथा केन्द्रीय अधिकोषप्रशासकानाम् उपवेशने भारतीयप्रतिनिधिमण्डलस्य नेतृत्वं विधास्यति। अयं कार्यक्रमः समसामयिक वैश्विक आर्थिक आह्वानानां सम्मुखीकरणे भारतस्य दृष्टिकोणानां पुरोधाय अथ च G20 सहभागिभिः सह सहयोगं सुदृढीकर्तुं भारताय उत्तमम् अवसरं प्रदास्यति। ततः परं न्यूयॉर्क नगरे श्रीमती सीतारामन् तत्रस्थानां प्रमुखाणां समवायानां मुख्यकार्यकारी अधिकारिभिः, वरिष्ठप्रतिनिधिभिः च सह निवेशगोल्मेज संगोष्ठ्यां भागं ग्रहीष्यति। उपराष्ट्रपतिः CP राधाकृष्णन् सहैव प्रधानमन्त्री नरेन्द्र मोदी विश्वसंस्कृतदिवसस्य पावनपर्वणि देशवासिभ्यः शुभाशयाः प्राकटयताम्। सामाजिकसञ्जालीयसन्देशे उपराष्ट्रपतिः राधाकृष्णन् प्रावोचत् यत् संस्कृतं भारतीयज्ञानस्य, दर्शनस्य, सभ्यतायाश्च शाश्वती भाषा वर्तते, यया देशस्य समृद्धसांस्कृतिकन्यासः, बौद्धिकपरम्परा च संरचिता। सः जनान् निवेदितवान् यत्ते संस्कृतस्य अमूल्यनिधेः संरक्षणं, संवर्धनं, प्रसारणं च कुर्युः। सहैव आगामिवंशम् एतया शाश्वतज्ञानपरम्परया च सह योजयेयुः, येन आधुनिकजगति अस्य महत्त्वं वर्धयेरन्। अपरत्र प्रधानमन्त्री नरेन्द्र मोदी न्यगादीत् यत् संस्कृतभाषायाः शाश्वतवैभवस्य आचरणार्थं श्रावणपूर्णिमायां विश्वसंस्कृतदिवसः आचर्यते। सः न्यवेदयत् यत् संस्कृतं भारतीयज्ञानस्य, चिन्तनस्य, सृजनशीलतायाश्च निरन्तरं वाहिका समजायत। अस्याः सकारात्मकः प्रभावः अद्यापि बहुषु क्षेत्रेषु दृश्यते। प्रधानमन्त्रिणा भारते समग्र विश्वस्मिन् च संस्कृतस्य अध्ययनाध्यापने संलग्नानाम् अथ च अस्याः शाश्वतसम्पदः आगामिवंशे प्रसाराय कार्यरतानां सर्वेषां विदुषां, साधकानां च भूरिशः प्रशंसा कृता। भारतस्य वेलावान् सेन्थिलकुमारः गतरात्रौ PSA बुडापेस्ट ओपन स्क्वैश स्पर्धायाः उपान्त्यचक्रे स्वदेशीयं क्रीडकं वीर चोटरानी इत्यमुं रोमाञ्चकद्वन्द्वे पराजित्य अन्तिमचक्रे स्वस्थानं निश्चितवान्। वेलावान् अद्य रात्रौ आयोज्यमाने अन्तिमचक्रे हंगेरी देशस्य स्थानीयप्रसिद्धक्रीडकेन बालाज फार्कश इत्यमुना सह प्रतिस्पर्धिष्यति इति वार्ताः।